सजोषसे मा वर्धन्तु वां गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे गीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपानश्च मे व्यानश्च मे असुश्च मे चित्तम् च म आधीतम् च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे हस्तानि च मे परोगुंषि च मे शरीराणि च मे ज्येष्ठ्यम् च म आधिपत्यम् च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुगम् च मे सुपथम् च म वृद्धम् च मरुद्धिश्च मे क्लिप्तम् च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे शम् च मे मयश्च मे प्रियम् च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सुश्च मे प्रसूश्च मे सीरम् च मे लयश्च मरुतम् च मे व्रतम् च मे अयक्ष्मम् च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वम् च मे अनमित्रम् च मे अभयम् च मे सुगम् च मे शयनम् च मे सोषा च मे सुदिनम् च मे च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रम् च म औतिथ्यम् च मे रयिश्च मे रायश्च मे पुष्टम् च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णम् च मे पूर्णतरम् च मे अक्षितिश्च मे कूयवाश्च मे अन्नम् च मे अक्षुश्च मे व्रीहयश्च मे यवाश्च मे आशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्पाश्च मे गोधुमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे अणवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यम् च मे अयश्च मे सीसम् च मे ऋपुश्च मे श्यामम् च मे लोहम् च मे अग्निश्च म आपश्च मे विरुदश्च म औषधयश्च मे कृष्णपच्यम् च मे अकृष्णपच्यम् च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तम् च मे वित्तिश्च मे भूतम् च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिर्
बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे त्वष्टा च महीन्द्रश्च मे दाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे अश्विनौ च महीन्द्रश्च मे मरुतश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे यौश्च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे मूर्धा च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च म उपागुंशुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे अधिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुद्भतीयाश्च मे महेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे उष्णश्च मे पाग्निवतश्च मे हारियोजनश्च मे सिद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्टियाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे परवश्च म उपरवाच्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आघवनीयश्च म आग्नेयग्रं च मे हविर्गानं च मे गृहश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अभृतश्च मे स्वागाकारश्च मे अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे दितिश्च मे द्यौश्च मे शक्परीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्ताम् ऋक् च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयोः वृष्ट्या बृहद्रतन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे द्रविश्च मे द्रवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चवाच्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे अष्टवाच्च मे पष्टौही च म उक्षा च मे वशा च म वृषभश्च मे वेहच्च मे अनड्वाच्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुर्दशश्च मे अष्टौ च मे द्वादश च मे षोडश च मे द्विगुंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुबश्च मूर्धा च व्यश्नियश्चाध्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च
ईडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्ता मदानि शगुंसि षद्विश्वे देवाः सूक्तवाच पृथिवीं मातर्मा माहि गुंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। शान्ति शान्ति शान्ति।